श्रीकामासिकाष्टकम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणं कामादधिव सञ्जीयात् कश्चिदद्भुतकेसरी। श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणं कामादधिव सञ्जीयात् कश्चिदद्भुतकेसरी। तपनेन्द्वग्निनयनः तापानपचिनोतु नः तापनीयरहस्यानां सारः कामासिका हरिः। आकण्ठमादिपुरुषं कण्ठीरवमुपरि कुण्ठितारातिं वेगोपकण्ठसङ्गाद्विमुक्तवैकुण्ठबहुमतिमुपासे। बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्कबन्धरमणीयं विषमविलोचनमीडे वेगवती पुलिनकेलिनरसिंहम्। स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटित प्रत्यङ्मुखावस्थितिः। प्रायेण प्रणिपेदुषां प्रभुरसौ योगं निजं शिक्षयन् कामानातनुतात् अशेषजगतां कामासिका केसरी। दिक्स्वरनखस्वरो क्षतहिरण्यवक्षस्थली निरर्गलविनिर्गलद् रुधिरसिन्धुसन्ध्यायिताः अवन्तु मदनासिका मनुजपञ्चवक्त्रस्य माम् अहं प्रथमिकामितः प्रकटिताः वा बाहवः। सटापटलभीषणे सरबसाट्टहासोद्भटे स्फुरत्कृधि परिस्फुटत् भ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटकेसरिन्दनुजडिम्भदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते। त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः इति निश्चितधीश्रयामि नित्यं नृहरे वेगवती तटाश्रयं त्वाम्। इत्थं स्तुतः सकृत् इहाष्टभिरेशपद्यैः श्रीवेङ्कटेशरचितैः त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान्। दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान्। इति श्रीकामासिकाष्टकं समाप्तं। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।